जरभूतानां त्वामियो भक्वये श्रियं यन्दान्दारयामि यदः कुङ्कुमविलेपनं मायने देवरायने धूर्वारोहन्तु पुष्पिने यदाष्टपुण्डरीकानि समुद्रस्य गृहायुमे यन्दस्वप्राङ्गणार्धमरिद्राजोर्न कुङ्कुमविलेपनं समर्पपदः पुष्पै पूजयामि ओम गम गणपतये नमः ओम शुभकाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकन्यकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूम्रकेतवे नमः ओम गणार्दक्षाय नमः ओम बालचन्द्राय नमः ओम प्रदण्डाय नमः ओम दूर्भकन्नाय नमः ओम हेरम्बाय नमः ओम कुन्दपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः श्री महागणाधिपतये नमो नमः नानाविध परिफलपत्र पुष्पाक्षतां समर्पयामि दिव्यपरिमलधूपम् ओम गजाननाय नमः विघ्नराजाय नमः विनायकाय नमः दैवातुराय नमः धिमुखाय नमः प्रमुखाय नमः सुप्रदीपाय नमः सुकृतये नमः सुराध्यक्षाय नमः सुरारिग्नाय नमः महागणपतये नमः मान्याय नमः महाकालाय नमः महाबलाय नमः हेरम्बाय नमः लंबजटाराय नमः हस्तग्रीवाय नमः महोदराय नमः मुदुर्कराय नमः महावीराय नमः मंगलस्वरूपाय नमः प्रमदाय नमः प्रथमाय नमः प्राज्ञाय नमः विघ्नकर्ते नमः विघ्नहन्त्रे नमः विश्वनेत्रे नमः विराटपते नमः वाक्पते नमः शृंगारणे नमः शितवत्सलाय नमः शिवप्रियाय नमः पार्वती प्रियपुत्राय नमः रुद्रा गणपतये नमो नमः नानाविध परिमलपत्र पुष्पाक्षतां समर्पयामि वरसुद्रवेदो गण्डाढ्यो गन्धवत्तमः आग्रे सर्वदेवानां धूपोऽयं प्रदर्ह्यता दिव्यपरिमलधूपमाग्रापयामि ओम वनस्पत्योर्भवे दिव्ये नानागन्धे सुतं विदः आग्रे सर्वदेवानां गणपति धूपमाग्रापयामि साक्षात् दीपं दर्शयामि धूपदीपान् शुद्धाचमनीयं समर्पयामि నమస్కారం చేసుకుని కొబ్బరి కొట్టండి గణపతికి మళ్ళీ బ్లాక్ బాస్టర్ సార్ శంకరవర ప్రసాద్ మళ్ళీ తర్వాత ఇది మనం అది కూడా మీ ఇద్దరే చేసాం మా या बलनेऽध्याबला पुष्पायाश्च पुष्पिनेः बृहस्पति प्रचोदास्तानामञ्जन्त्वगम्मदः కొద్దిగా నీళ్లు ప్రోక్షణ చేసి నైవేద్యం పెట్టండి ओम भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षभिर्यत्राः तिरैरङ्गे सुष्ठुभागं सस्तनोभिः वसेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृत्यस्तवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न चार्क्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ओम शान्ति शान्ति शान्तिः महागणाधिपतये नमः यथाशक्तिः नारिकेल अमृतनैवेद्यं समर्पयामि ओम प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानयं समर्पयामि अस्तो प्रक्षालयामि पाद प्रक्षालयामि शुद्ध आचमनीयं समर्पयामः ताम्बूलार्धक्षतां समर्पयामि भोगे परे जगर्पूरे नागमल्लीदलेरुतं मुक्ताचोलसमायुक्तं ताम्बूलं प्रदर्ह्यताम् हिरण्यपात्रं मदापूर्णं ददाति प्रियसानिधि एकदा ब्रह्मणः पहरति एकदेव यजमानः यस्तेजो ददाति कर्पूरमहामङ्गलनिरान् दर्शयामि नमस्करोमि बोल गजानन भगवान की जय बोल गजानन भगवान की जय
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् श्रीमहागणाधिपतये नमः पादारविन्दयोः वेदोक्तदिव्यसुवर्ण मन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिणपराधपूर्वक नमस्कारां समर्पयामि यशदमृत्याजनामोक्यतमः क्रियादिशो नो न सम्पूर्णतां यादिशुद्ध्यो वन्दे तमुच्युतं मंत्रहीनं क्रियाहीनं भक्तिहीनं श्रद्धाहीनं यत्पूजितं मया देव परिपूर्णं तदास्तु ते अनया ध्यान आवाहनादि षोडशोपचार पूजा च भगवान् सर्वात्मकः एवत्फलं श्री महागणपतिदेवतार्पणमस्तु सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु समस्तमङ्गलानि भवन्तु ओम शान्ति शान्ति शान्तिः गणपतिगं ब्रह्मणस्पद आनशृण्वन्नोतमेस्यतहादनं श्री महागणाधिपतिं लोकपालकमावाहयामि स्थापयामि पूजयामि महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् लक्ष्मीमावाहयामि स्थापयामि पूजयामि स्मरामि स्मरामि वेंकटेश प्रयच्छ प्रयच्छ अलवेल मंगा पद्माव समित्र वेंकटेश्वर स्वामी देवताये नमो नमः आवाहयामि स्थापयामि पूजयामि प्रणो देवी सरस्वती वाजे बिरवाजनेवती सरस्वत्यै नमो नमः महाधरतिमावाहयामि स्थापयामि पूजयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् दक्षिणामूर्तये नमो नमः आवाहयामि स्थापयामि पूजयामि औपचारिक स्नानं समर्पयामि सकलदेवताये नमो नमः औपचारिक स्नानं समर्पयामि कलशेष महाविष्णुमावाहयामि इदं विष्णुचक्रमे धृतादेवतं समोढमस्य पाकं सुरे विष्णुमावाहयामि स्थापयामि पूजयामि महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् लक्ष्मीमावाहयामि स्थापयामि पूजयामि अध्येवता प्रत्ययदेवता सहित सकलदेवतमावाहयामि स्थापयामि पूजयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं परिकल्पयामि सुवर्णनवरत्नाकजदिंहासनं समर्पयामि पादयोः पाड्यं हस्तयोर्घ्यं नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीवेङ्कटेशो वासुदेव प्रद्युम्नामित विक्रमः संकर्षणानिरुद्धश्च शेषाद्रिपतिरेवच जनार्दन पद्मनाभ कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षो सर्वदेवस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता भूधर पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भोवन्तैकमोजगः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानंद गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेव कवचं सर्वदेव शिखामणिः इति कीर्तितं यस्य विष्णोर्वदिते सुतः त्रिकाले पटे नित्यं पापं तस्य न विद्यते राजद्वारे पटे अद्घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदण्डॄणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समो देवो न भूरो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्री ब्रह्माण्डपुराणे ब्रह्मनारसंवादे वेङ्कटगिरिमहात्म्ये श्री लक्ष्मी वेङ्कटेशाय नमः नानाविध परिमलपत्रपुष्पाक्षतनामावळि पूजां समर्पयामि हरिणीं सुवर्णरतदश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदा ममावह जातवेद लक्ष्मीं मनपगामिनीं
यस्यां हिरण्यं विन्देयङ्गामः संवरुजानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवी वक्वये श्रीर्मा देवी जुजदा तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वक्वये श्रियं चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोत बिल्वः शबलानि तपसानदन्तमायान्दरायाश्च बाह्या अलक्ष्मी उपहितुमां देवतगः कीर्तिश्च मणिना सह प्रादुर्भूतास्मि रास्मेऽस्मिन् कीर्त्यमद्यं ददातु मे क्षिप्तिमासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमजमद्यं च सर्वाण्यन्न मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणी ईश्वरे गुं सर्वभूतानां त्वामियो वक्वये श्रियं गोतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्यः समयि श्रीशयदां यदः प्रजाभूतामहि सम्भवकर्दमा श्रियं भाजय मे कुले मातरं पद्ममालिनी आपश्यन्तु जिग्धानि जिक्लेदव समे गृहे निज देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीं सूर्यां हिरण्मये लक्ष्मीं जातवेदो ममावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं चन्द्रां हिरण्मये लक्ष्मीं जातवेदो ममावः ताम् आवह जातवेद लक्ष्मीमनपगामिनीं हिरण्यं यस्यां हिरण्यं प्रभूतं गावोदाश्वानि विन्ध्येयं पुरुषानः यस्य चिप्रगतो भूत्वा जुहुजा दाज्यमन्वहम् पञ्चदशञ्जात्रिकामः सततं जपेद अश्वधायी दगोदायि धनधायि महाधने धनं मे जुजदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्तिष्वाधिकवेरतुं प्रजानां भवसि माता आयुष्मन्तं करोतु मा क्रोधनजमात्सर्यन्न लभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा भावरिदिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजनवब्रह्मदिशो जयः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मधलायताक्षी विष्णुप्रिये विष्णुमनोनुकूले तत्पादपद्मं महिसन्निधस्वा पद्मासनस्था विपुलकटितटी पद्मभद्रायताक्षी गम्भीरावर्तना विस्तनवर्णमिदा शुभ्रभस्तोत्तरीया लक्ष्मीर्वेङ्गजेन्द्रैर्मणगणयुतैः स्नापिता हेमकुम्भैः नित्यं तावत्महस्ता मम सुहे सर्वमाङ्गल्ययुक्ता शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां करेर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहम्बां जगदीश्वरेन्दां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् भवे भवेनादि भवे भवस्वमान् बहोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः गुरुराज विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु तदा शिवो
वनस्पुरदोपेदो गण्डाढ्यो गन्धवत्तमः अग्रे सर्वदेवानां धूपोऽयं धूपोऽयं प्रदुरक्ष्यता धूपमाग्रापयामि साक्षितवृत्तिं दर्शयामि धूपदीपान्तान् दर्पयामि नैवेद्यान् निवेदयामि या फलनीर्या आफला आपुष्पायाश्च पुष्पिणीः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्वदा वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष हेवेदगुं सर्वम् यद्भूतं यच्च भव्यं मृतामृतत्वस्य जानः यजन्मेरातिरोहति एतावानश्च महिमा तोज्जायांश्च पूरुषः पादश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोत्तपदै पुरुषः पादस्येह भवात् पुनः ततो विश्वं जक्रामद शासनानशने अभि विराजो अधिपुरुषः पश्चात् भूमिमदो पुरः देवायज्ञमदन्वता ग्रीष्मयुग्मः शरद्दभिः त्रिसप्तसमितकृताः अभवन् पुरुषं भजो पुरुषं जातमग्रतः साध्यारुजयश्च सर्वहुतः अमृतं वृषदाज्यं पशोगस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये संहृतं वृषदाज्यं पशोगस्थागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञ सर्वहुतः उजस्सामानिरग्निरे छन्दागोऽसि जग्निरे तस्मादश्व अजायन्त गावो जग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः परिदाव्यकल्पयन् मुखन्यमस्य कौ बाहु बाहोरपादावुश्चैदे ब्राह्मणस्य मुखमासीत् बाहोराजन्यकृतः ऊरो तदस्य यद्वैष्यः पद्भ्यागो शूद्र अजायत चन्द्रमा मनसो जातः चक्षो सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् भाजुरजायत नाभ्यासीदन्तरिक्षं कृष्णोऽध्यौ समवर्धत पद्भ्याम्बोमिर्धिश्रात्रात् तथा लोकागो अकल्पयन् वेदाहमेदं वरजं महान्तम् आदित्यवर्णं तमदस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन यथास्ते दादा पुरस्ताज्जमदा जहारा विद्वान् प्रतिदशतस्रः तमेवं विद्वानमृतः भवति यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योन्यो मरीचीनां पदमिच्छन्ति वेदजः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वजो देवेभ्यो जातः नमरुषाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् स देवा असन्मदे ते लक्ष्मीश्च पत्न्यौ अहोरात्रे भास्वे नक्षत्राणि रूपम् अश्विनो वासो इष्टं मनिषाणाम् मनिषाणाम् सर्वं मनिषाणाम् ॐ दशय्यारावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिघातु भेषजं चन्नास्तद्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः हरिः ॐ सिन्ध्वा सिञ्चामयजुषा प्रजा हितप्रदाय नमः श्रद्धायै नमः विभूत्यै नमः सुरभ्यै नमः परमात्मिकायै नमः वाचे नमः पद्मालया नमः पद्मा नमः जय नमः स्वाहा नमः सदा नमः सुधा नमः धन्या नमः हिरण्मया नमः लक्ष्मे नमः नित्यपुष्टा नमः वां विभावर्ते नमः आदित्ये नमः दीप्ते नमः दीप्ता नमः उदा नमः उदारण्ये नमः कमला नमः कान्ता नमः कामाक्षे नमः क्रोधदम्बा नमः अनुग्रहपदा नमः वां दीप्ताय नमः लोकजोग विनाशिन्ये नमः वर्णा नमः लोककल्याण निधये निधये